त्वा गणपतिगुं हवामहे कविं कवीनामुपवस्त्रवस्त्रमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः ॐ श्री महागणाधिपतये नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री वेदपुरुषाय नमः। ॐ श्री गुरुभ्यो नमः। हरि ओम्। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति। ॐ अग्निर्वापमायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति। ॐ वायुर्वापमायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति य एवं वेद योपामायतनं वेद